व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य द्वितीयपादस्य व्याख्यानं साम्प्रतं प्रचलति। तत्र अद्य शेषे इति सूत्रस्य व्याख्यानं भवति। इतः पूर्वं यत् सूत्रमासीत् नडादीनां कुक्ष तस्य विषये पूर्वदिने विचारः सञ्जातः। यत्र कुक इति वा करणीयं कुट वा इति करणीयं। यतो हि यदा कुट स्यात् टित्वात् आदि स्यात् आदौ तस्य असहागमः स्यात्। कुक यदि यदा क्रियते तर्हि अन्त्यावयवः भवति एवं रूपेण अत्र विचारः सञ्जातः। यद्यपि संयोगात् सिद्धम् इति वार्तिकेन अत्र संयोगः करिष्यते कः एष यत्नश्चोदते संयोगो नाम चकारः कर्तव्यः कुट च किंच यच्चान्यत् प्राप्नोति किंच यच्चान्यत् प्राप्यते किंचान्यत् प्राप्यते आदेशः यादेशः प्राप्नो सोऽपि सिद्ध्यति। किन्तु अत्र सूत्रभेद प्रसंगः सूत्रभेदवारणाय अत्र उक्तं पूर्वान्ते ह्रस्वत्व निपातनात् एतत्सिद्धम्। अत्र निपातनं किं भवति क्रुञ्चा ह्रस्वत्वं च अर्थात् अत्र क्रुङ् इति भवति ह्रस्वोऽपि भवति। अतः अत्र कुट इति नोच्यते कुक इत्येव उच्यते। तेन अत्र कार्यं सिद्ध्यति एवं रूपेण अत्र मुख्यतया व्याख्यानं भगवता भाष्यकारेण एतत् सूत्रस्य विहितमासीत्। शेषे इति सूत्रस्य व्याख्यानावसरे तत्र तावत् काशिकाकारः एतत् सूत्रं व्याचक्षाणः ब्रवीति शेषे इति अधिकारसूत्रं शेषे इत्यधिकारोऽयं यान् इतः ऊर्ध्वं प्रत्ययान् अनुक्रमिष्यामः ते शेषेऽर्थे वेदितव्याः। अत्र शेषे इति सूत्रम् अधिकारसूत्रेण अंगीक्रियते। उक्तादन्यः शेषः इति शेषपदार्थः भवति। एतस्मात् पूर्वं किम् उक्तमस्ति तो अत्र एतस्मात् पूर्वं तत्र पूर्वं सूत्रं यद् वर्तते तत् सूत्रम् अस्ति तत्र अपत्य विषयकं यः अपत्य विषये तत्र कार्यं करोति तत् सूत्रम् अत्र यत्र अपत्यार्थः सम्यक्तया उक्तः वर्तते तत्सूत्रं वर्तते तस्यापत्यमिति सूत्रम्। अत्रैव अर्थनिर्देशः पूर्वं तद्धित विषये विहितः वर्तते तो तस्यापत्यम् इति सूत्रं तत्र पूर्वमस्ति। यः अपत्यार्थे अणादिप्रत्ययं करोति। इतः पूर्वं तत्र शेषे इत्यस्मात् सूत्रात् पूर्वं यत् सूत्रं वर्तते यत्र अर्थनिर्देशः कृतः अस्ति तत्र तानि चत्वारि सूत्राणि सन्ति। तानि सूत्राणि वर्तन्ते तावत्
चत्वारि सूत्राणि तानि सन्ति तदस्मिन्नस्तीति देशे तन्नाम्नि ते निर्वृत्तं तस्य निवासः अदूरभवश्च। तो एवं अपत्यादि चतुरार्थ्यंत ये अर्थाः कथिताः सन्ति तेभ्यः भिन्नः यः अर्थः सः अत्र शेषत्वेन अत्र स्वीकृतः वर्तते। अतएव सिद्धान्तकौमुद्यामपि तथैव उक्तमस्ति मूले एव एतत् विषयकं तात्पर्यं मनसि कृत्य एव तत्र लिखितमस्ति यत् अपत्यादि चतुरर्थ्यन्तादन्योऽर्थः शेषः तत्र अनादयः स्युः इति उक्तं तत्र सिद्धान्तकौमुद्याम्। अनयैव रीत्या अत्रापि उच्यते उपयुक्तात् अन्यः शेषः। यस्य उपयोगः पूर्वं यस्य अर्थस्य उपयोगं पूर्वं विहितः सः अर्थः अत्र वर्तते उपयुक्तः अर्थः। तस्माद् अन्यः यः अर्थः स शेषत्वेन उच्यते। सः उपयुक्तः अर्थः कः वर्तते यस्य उपयोगो कृतो वर्तते अपत्यादिभ्यः चतुरर्थपर्यन्तेभ्यः अन्यः अर्थः शेषः इति शेषपदार्थः अत्र सम्यक्तया काशिकाकारेण व्याख्यातः। तस्य इदं विशेषः ह्यपत्यसमूहादयः तेषु घादयो मा भून् इति शेषाधिकारः क्रियते। अत्र शेषाधिकारः किमर्थः अत्र विहितः तत्र उच्यते तस्य इदं विशेषः केते विशेषः अपत्यसमूहादयः अर्थात् तस्यापत्यम् इत्यारभ्य तस्य समूहः इति पर्यन्तं ये अर्थाः कथिताः तेषु अर्थेषु राष्ट्रावापारात् घकौ इत्यादि सूत्रैः घ ख प्रभृतयः प्रत्ययः मा भवेयुः एतदर्थम् अत्र शेषाधिकारः क्रियते। अतएव अत्र उक्तं तस्येदं विशेषः ह्यपत्यसमूहादयः तेषु घादयो मा भूवन् इति शेषाधिकारः अत्र क्रियते। एवं शेषाधिकारस्य प्रयोजनमत्र कथितं भवति। किञ्च सर्वेषु जातादिषु घादयो यथा स्युः अनन्तरेण इव अर्थादेशेन संबन्धित्वेन कृतार्थता मा ज्ञायि इति साकल्यार्थम् अत्र शेषवचनं वर्तते। अर्थात् सर्वेषु तत्र जातः तत्र भवः इत्यादि विशेषेषु अर्थेषु ये घादयः प्रत्याः कथिताः वर्तन्ते अनन्तरेण इव अर्थनिर्देशेन तत्र अर्थनिर्देशं विनैव ते प्रत्ययः संबन्धित्वेन कृतार्थता तत्र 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 मा ज्ञायि इति साकल्यार्थं शेषवचनं तत्र शेष वचनेनैव तत्र जायते। तत्र तदर्थं तत्र कस्यापि अन्यस्य वचनस्य आवश्यकता नास्ति। यतो हि अग्रे प्रत्ययः एवं भूताः कथिताः भविष्यन्ति राष्ट्रावापारात् घकौ तेन राष्ट्रियः अवारपारिणः शेषे इति लक्षणं चाधिकारश्च इति नूतनः विचारः। यतो हि अत्र यः शेष तत्र अधिकारः भवति स विधिसूत्रं तत् स विधिसूत्रत्वेन न अङ्गीक्रियते। अत्र शेषे इति लक्षणं चाधिकारश्च लक्षणं नाम विधिसूत्रं। शेषे इति विधिसूत्रमपि वर्तते एवञ्च अधिकारसूत्रमपि वर्तते। तत्र विधिसूत्रं किमर्थम् यतो हि चक्षुषा गृह्यते चाक्षुषं रूपं श्रवणेन गृह्यते श्रावणः शब्दः एवमेव दृशदेन पिष्टाः दृशदि पिष्टाः दार्शदाः सक्थवः उलूखले क्षुण्णः औलूखलः यावकः अश्वयूयते आश्वरथः चतुर्भिः उह्यते चातुरमशकटं चतुर्दश्यां दृशे चातुर्दशं रक्षः। अत्र गृह्यते एवमेव पिष्टाः क्षुण्णः उह्यते
दृश्यते एते अर्थाः न केषुचित् सूत्रेषु कथिताः वर्तन्ते तर्हि एतेषां प्रयोगाणां सिद्धिः कथं भवितुमर्हति इति कृत्वा अत्र शेष इति सूत्रम् अधिकारसूत्रत्वेन यथा अभिमतं वर्तते तथैव लक्षणसूत्रत्वेन अभिमतं भवति तेन एते सर्वेपि प्रयोगाः अनेन सिद्ध्यन्ति इति एतस्य मुख्यं तात्पर्यम् अत्र वर्तते। एवं रीत्या शेष इति सूत्रस्य व्याख्यानं काशिकाकारेण विहितं वर्तते। अधुना वयं भाष्यदृष्ट्या विचारं कुर्मः। भाष्यकारः अत्र किं कथयति? भाष्यकारः कथयति शेष इति शेष इत्युच्यते कः शेषो नाम शेष इति उच्यते। शेष इत्यस्य अर्थः एव भवति उक्तादन्यः शेषः यः उक्तः वर्तते तस्मात् यः अन्यः सः शेषः। तत्र के प्रत्ययं भूताः ये के अर्थाः एवं भूताः ये पूर्वं कथिताः वर्तन्ते तदा उच्यते अपत्यादिभ्यश्चतुरर्थपर्यन्तेभ्यः ये अन्ये अर्थाः स्वशेषाः यतो हि तस्यापत्यम् इत्यतः तस्य समूहः इति यावत् ये अर्थाः कथिताः सन्ति ते सर्वे अशेषाः वर्तन्ते ते शेषाः न सन्ति। अपत्यादिभ्यः चातुरर्थपर्यन्तः तत्र चातुरर्थेषु तत्र अन्तिमं सूत्रं वर्तते तस्य समूह इत्यर्थः। तदपर्यन्तेभ्यः ये अन्ये एतेभ्यः ये अन्य अर्थाः सन्ति ते अर्थाः अत्र शेषत्वेन कथिताः वर्तते। ये अन्ये अर्थाः स्वशेषः इत्युच्यते। किमर्थं पुनः शेषग्रहणं क्रियते? अत्र शेषग्रहणस्य आवश्यकता का वर्तते? शेषे घादयो यथा स्युः स्वार्थे मा भुवन इति तात्पर्यं किमस्ति? यत्र साक्षात् अर्थनिर्देशः सूत्रेषु तदा तस्मिन्नेव अर्थे तस्मात् प्रातिपदिकात् ते प्रत्ययविशेषाः विधीयन्ते। यत्र अर्थनिर्देशः सूत्रे नास्ति तर्हि स्वप्रत्ययः प्रकृत्यर्थे भवति इति नियमः। अतः अत्र चेत् अत्र कस्यचित् अर्थविशेषस्य निर्देशः न स्यात् तर्हि एते घादयः प्रत्ययः स्वार्थे भवेयुः ते स्वार्थे न भवन्तु अर्थविशेषेव तेषां विधानं भवेन्नाम एतदर्थमत्र शेषग्रहणं क्रियते। किमर्थं पुनः शेषग्रहणं क्रियते? शेषे घादयो यथा स्युः स्वार्थे मा भुवन इति भाष्यतात्पर्यम्। नैतदस्ति प्रयोजनम् अत्र भाष्यकारः कथयति एतत् प्रयोजनं तु न भवितुमर्हति। कथं न भवितुमर्हति? इदं तावत् अयं प्रष्टव्यः अणादयः स्वार्थे कस्मान्न भवन्ति। एते अणादयः प्रत्ययः स्वार्थे कस्मान्न भवन्ति? तत्र स्वार्थे भवन्तु नाम अर्थनिर्देशः नास्ति चेत् उच्यते अपत्यादिषु अर्थेषु अणादयः विधीयन्ते तेन स्वार्थे न भविष्यन्ति। यतो हि अत्र प्राग्दिव्यतो अण् इति सूत्रात् अत्र अण् इत्यस्य अधिकारः चलति। तेन सर्वत्र अण् प्रत्ययाः भवन्ति इति तात्पर्यं वर्तते। यतो हि यदा अत्र द्वितीयपादः प्रारभ्यते द्वितीयपादस्य प्रारम्भे एव अत्र एतत् सूत्रं वर्तते। क्षम्यतां तत्र प्रथम अध्याये एव प्रथम पादे एव चतुर्थाध्यायस्य प्रथम पादे एव तत्र पूर्वं तत्र अर्थनिर्देशः वर्तते अथ च प्रत्ययनिर्देशः वर्तते। तेनैव रूपेण तत्र तस्य अधिकारः यथा वर्तते तस्य अधिकारस्य तेन रूपेण सत्वात् तस्य तत्र अनुवृत्तिर्भवति। यथा अत्र तद्धितप्रकरणे तत्र प्रथमं यत् प्रत्ययस्य कृते अधिकारसूत्रं वर्तते यस्य अधिकारे एते सर्वेपि तत्र प्रत्ययाः तत्र पूर्वं तत्तं प्रबाध्य प्रवर्तन्ते
तत्सूत्रम यथा पूर्वमस्माभिः प्राग्दिव्यतो अण् इति सूत्रम् एतस्यैव अनुवृत्तिः तेन दिव्यति खनति जयति जितम् इति यावत् अण् प्रत्ययस्य अधिकारः इति यावत् नहीं एतस्मात् पूर्वम् अत्र अधिकारः प्राग्दिव्यतो अण् तेन दिव्यति खनति जयति जितम् इत्यतः प्राक् अण् प्रत्ययस्य अधिकारः वर्तते। तर्हि एते अण् प्रत्ययाः ये कथिताः सन्ति ते अपत्यादि अर्थेषु कथिताः वर्तन्ते, स्वार्थे नैव कथिताः वर्तन्ते। चेत् अत्र कस्यचित् अर्थस्य निर्देशः न स्यात्, कस्यचित् प्रतिबन्धः न स्यात्, तर्हि अत्रापि एते प्रत्ययाः अणादि प्रत्ययाः तत्र स्वार्थे न भवेयुः, अपि तु अपत्यादिषु अर्थेषु भवेयुः। ते तस्मै तेषु अर्थेषु न भवन्तु। एतदर्थम् अत्र अपतत्र शेषे इति क्रियते। शेषे घादयो यथा स्युः स्वार्थे म भुवन् इत्यर्थम् अत्र वर्तते। उच्यते नैतदस्ति प्रयोगति भवता यत् प्रयोगं तन्नास्ति। इदं तावत् द्रष्टव्यः प्रष्टव्यः अणादयः स्वार्थे कस्मान्न भवन्ति इति प्रष्टव्यः। अपत्यादिषु अणादयो विधीयन्ते तेन स्वार्थे न भविष्यन्ति। इमेऽपि हि तर्हि जातादिषु अर्थेषु विधीयन्ते तेन स्वार्थे न भविष्यन्ति। तात्पर्यम् इत्थं वर्तते। इमेऽपि ये प्रत्ययाः कथिताः ते जातादिषु अर्थे भविष्यन्ति न स्वार्थे भविष्यन्ति। कथं पुनः ये उच्यमानाः घादयोः अत्र जातादि शक्याः अपि गातुं। यतो हि अर्थनिर्देशः तु जातादीनाम् अर्थानां निर्देशः पश्चात् वर्तते, अधुना तु नास्ति। तर्हि अत्र घादयः प्रत्ययः जातादिषु कथं भवितुमर्हन्ति इति प्रश्नः भवति। उच्यते अनुवर्तिष्यन्ते तत्र घादयः, अर्थात् घादीनां तत्र अनुवर्तनं भविष्यति। पुनः प्रश्नः भवति यदि अनुवर्तन्ते घादयः या या परा प्रकृतिः तस्याः तस्याः पूर्वे पूर्वे प्रत्ययाः प्राप्नुवन्ति। तत्र एवं स्यात् यदा घादयः अनुवर्तन्ते तो या या परा प्रकृतिः तस्याः तस्याः पूर्वे पूर्वे ये प्रत्ययाः कथिताः सन्ति ते सर्वे प्राप्ताः स्युः। एवं तर्हि जातादिषु अर्थेषु घादीन् अपेक्षिष्यामहे। तो अत्र तेषामेव अपेक्षा स्यात्। एवं तर्हि जातादिषु घादीन् अपेक्षिष्यामहे। तदा उच्यते अयुक्ता एवं बहुना अपेक्षा एवं अयुक्ता वर्तते। तो अपेक्षमाणः अयम् अनन्तरं योगम अपेक्षेत। अपेक्षमाणः अयम् अनन्तरं योगम अपेक्षेत, अनन्तर सम्बन्धस्य अपेक्षां कुर्यात्। तो बहुना अपि अपेक्षा भवति। तत् यथा कषादिषु यथा विध्यनुप्रयोगः इति सूत्रमत्र वर्तते। तद् यथा कषादिषु यथा विध्यनुप्रयोगः कषादि यथा विध्यनुप्रयोगः भवति। तो एवं स्वसामान्यकं स्वविशेषकं सर्वम् अपेक्षितं स्यात्। एतदर्थम् अत्र शेषाधिकारः क्रियते इति कथनस्य आशयः। पुनः अत्र प्रश्नः भवति अथवा पुनः अस्तु अनुवृत्तिरेव भवतु, शेष इत्यधिकारः तत्र मास्तु। तदा उते ननु चोक्तं या परा प्रकृतिः तस्याः तस्याः पूर्वे पूर्वे प्रत्ययाः प्राप्नुवन्ति इति। अयं दोषः यः पूर्वं दत्तः आसीत् यत् तत्र या परा प्रकृतिः तस्याः तस्याः पूर्वे पूर्वे प्रत्ययाः प्राप्नुवन्ति। उच्यते नैष दोषः। अत्र दोषः न, सम्बन्धम् अनुवर्तिष्यते। तत्र सम्बन्धम् अनुवर्तिष्यते। यस्मात् प्रातिपदिकात् यः प्रत्ययः कथितः तस्मादेव प्रातिपदिकात् सः प्रत्ययः जातादिषु अर्थेषु भविष्यति। कश्चन अन्यः प्रत्ययः या अथवा अन्यस्याः प्रकृतेः सः प्रत्ययः न भविष्यति। यथा राष्ट्रावार पाराद्धकौ इत्यत्र राष्ट्र शब्दात् अवार शब्दात् पार शब्दात् अत्र घ प्रत्ययः ख प्रत्ययः कथितः वर्तते। एवं ग्रामाद् यखयौ इत्यत्र सूत्रेण ग्राम शब्दात् य प्रत्ययः ख प्रत्ययः कथितः वर्तते। तो एवं राष्ट्र शब्दात् अवार पार शब्दात् एव घ ख एते प्रत्ययाः स्युः। कत्रादिगण पठितेभ्यः एव ढक प्रत्ययः स्युः, ढ प्रत्ययः स्यात्। एवं राष्ट्र अवार पाराद् घकौ ग्रामाद् यखयौ इत्यादि ये प्रत्ययाः तस्याः तस्याः प्रकृतेः स एव प्रत्ययः स्यात्, कश्चन अन्यः न स्यात्। अतः अत्र अनुवृत्तौ सत्यामपि दोषः नास्ति। पुनः शेषाधिकारः कथं क्रियते इति प्रश्नः जागर्ति।
तदा उच्यते अथ उत्तरं पठति शेषवचनं घादीनाम् अपत्यादिषु अप्रसंगात् भवतु नाम जातादिषु ते घादयः प्रत्ययः स्युः किन्तु शेषैति सूत्रस्य अभावात् अधिकार सूत्रस्य अभावात् अपत्यादिषु अर्थेषु अपि घादयः प्रत्ययः स्युः राष्ट्रे निवासः यस्य इति राष्ट्रियः एवं रूपेण तत्र स्वरूपं स्यात् एवं तत्र राष्ट्राणां समूहः राष्ट्रियः इत्यपि अर्थः स्यात् तेषु अर्थेषु तथा प्रत्ययः न स्यात् एतदर्थं शेष इत्यधिकारः आवश्यकः तो शेषवचनं घादीनाम् अपत्यादिषु अप्रसंगार्थं शेषवचनं क्रियते शेषे घादयो यथा स्युः अपत्यादिषु मा भूवन् इति अत्र प्रस्थापितवान् अग्रे तावत् अत्र पुनः तर्कः उपस्थाप्यते भाष्यकारेण वार्तिककारेण च तस्येदं वचनात् प्रसंगः भवतु नाम तत्र एवं रूपेण न भवन्ति किन्तु इदं शब्देन समेषाम् अर्थानां ग्रहणं भवितुमर्हति तस्येदं विज्ञेयः एते अपत्यं समूहः निवासः विकारः एते सर्वेपि अर्थाः इदं शब्देन अत्र एते गृहीताः स्युः तदा किं स्यात् तदा उच्यते विप्रतिषेधः सिद्धम् अत्र विप्रतिषेधः सिद्धं भवति अनादयः क्रियन्तां घादय इति किमत्र कर्तव्यम् अनादयः भवन्ति विप्रतिषेधेन अनादयः अत्र विप्रतिषेधेन भवन्ति तदा उच्यते अनादयः भवन्ति विप्रतिषेधेन इत्यस्य तात्पर्यम् अत्र कैयटः कथयति पूर्व विप्रतिषेधात् इति भावः पूर्वविषेधात् भविष्यति न वा परत्वात् घादीनां न वा एष युक्तः विप्रतिषेधः अयं विप्रतिषेधः तत्र न भवितुमर्हति युक्तः नास्ति युक्तः नाम तर्कसङ्गतः नास्ति इत्यर्थः किं कारणं किमर्थं नास्ति तर्कसङ्गतः तत्र विप्रतिषेधः उच्यते परत्वात् घादीनां विप्रतिषेधे परम् इत्युच्यते पूर्वे च अनादयः परे घादयः सन्ति अतः अत्र एतेषां तत्र अनादीनां परत्वं कथं स्यात् परे अनादयः करिष्यन्ते अत्र प्रश्नः भवति पूर्वे च अनादयः परे घादयः इति ततः अणप्रत्ययः पूर्वं वर्तते परत्वात् तत्र कथं स्यात् भवितुमर्हेत् इति प्रश्नः तद्विषये उच्यते परे अनादयः करिष्यन्ते अनादयः परे करिष्यन्ते कथमिन् सूत्र विपर्यासश्चैवं कृतो भवति यदा इत्थं कृते सूत्र विपर्यासस्य तथा सूत्रस्य तत्र विपर्यासः नाम तत्र तेन रूपेण तस्य पूर्वत्वं न स्यात् यतोहि तत्र अतः अत्र विपरीतापत्तिः भवितुमर्हेत् एवम् अत्र अतएव उच्यते तत्र अग्रेपि तस्य विषये भाष्यकारः कथयति अणपवादत्वाच्च अणविषये घादिप्रसङ्गः यतो हि घादयः प्रत्ययाः अणप्रत्ययस्य अपवादभूताः अनादयः अणपवादत्वात् तत्र अणपवादत्वाच्च अणविषये घादिप्रसङ्गः अर्थात् यत्र अणविषयः वर्तते तत्र घादीनां प्रसङ्गः स्यात् घादिप्रत्ययः अत्र स्युः घ ख प्रभृतयः प्रत्ययः स्युः अण अपवादत्वाच्च घादीनाम् अणविषये घादयः प्राप्नुवन्ति तदा एतस्य समाधानं कथं स्यात् इति विषये अत्र भाष्यकारः कथयति नैष दोषः अत्र दोषः नास्ति कथं दोषः नास्ति तत्र भाष्यकारः कथयति इति पाणिनेः एव तथा कथनं वर्तते न अस्माकम् आचारप्रवृत्तिर्ज्ञापयति न अणविषये घादयः भवन्ति अणविषये घादयः न भवन्ति इति विषये भगवतः पाणिनेः आचार्यस्य प्रवृत्तिरेव ज्ञापयति कथं ज्ञापयति यदा एकं सूत्रं वर्तते फेश्च च अर्थात् फिय प्रत्ययान्तात् छ प्रत्ययः भवति
तो फिय प्रत्ययान्ता छ प्रत्ययः भवति यत् अत्र फियान्ता छम प्रत्ययम शास्ति शास्त्रकारः तेन ज्ञायते तत्र अण विषये घातयः न भवन्ति उच्यते अग्रे तत्र नैतदस्ति ज्ञापकम् एतद् ज्ञापकं न भवितुमर्हति कथं फिनर्थम् एतस्य अर्थात तत्र फिन विषये तत्र एतस् भविष्यति तर्हि केवलं तत्र फिन विषये एव तत्र तात्पर्यं तथा वर्तते अन्यस्य कृते तत्र तात्पर्यं नास्ति इत्यर्थः अत्र एतद् विषये अत्र अग्रे भाष्यकारः कथयति सौवीर गोत्रेषु इति वर्तते न च फिनन्तं सौवीर गोत्रमिति अत्र सौवीर गोत्रेषु इति वर्तते अत्र यत् सूत्रम् अत्र हेश्च च इति यत् सूत्रं वर्तते इतः प्राक् अत्र किमस्ति अत्र उच्यते सौवीर गोत्रेषु इति वर्तते तो सौवीर गोत्रेषु इति वर्तते इत्यस्य किं तात्पर्यं भवति यतो हि फेश्च च इति सूत्रात् प्राक् सूत्रं वर्तते वृद्धाष्टक सौवीरेषु बहुलम् इति सूत्रं वर्तते वृद्धाष्टक सौवीरेषु बहुलम् तत्र एतस्मिन् सूत्रे अत्र कथयति सूत्रकारः कथयति यत् सौवीर गोत्रात् अपत्ये अर्थे बहुलं ठक् प्रत्ययो भवति कुत्सने गम्यमाने इति सूत्रस्य तात्पर्यं वर्तते अत्र सौवीर इति कश्चन ऋषि विशेषात् तत्र सौवीरेषु सौवीर गोत्र विषये अत्र चिन्तनमस्ति तद्विषये अत्र एवं उच्यते अतः फेश्च च इति सूत्रे अत्र सौवीर इत्यस्य अनुवृत्तिर्भवति सौवीर गोत्रेषु इति वर्तते न च फिनन्तं सौवीर गोत्रमस्ति यत् फिन् प्रत्ययान्तः यः शब्दः सः सौवीर गोत्र विषयकः नास्ति इति कृत्वा तत्र फेश्च च इति सूत्रेण तत्र छ प्रत्ययः न भवितुमर्हेत् गोत्रग्रहणं सामूहिकेषु ज्ञापकं दैव यातव ग्रहणं वैषयिकेषु भास्त्राणि ग्रहणं नैवासिकेषु तत्रैव उच्यते यत्र गोत्रग्रहणं भवति तत्र सामूहिकेषु ज्ञापकं भवति अर्थात् सामूहिक विषये तस्य कथनं जायते न केवलं एकस्य विषये एवं दैव यातव ग्रहणं यत्र दैव शब्द से यातव शब्द से ग्रहणं तत्र वैषयिकेषु विषय विषये तत्र एतस्य चिन्तनं भवति एवं तत्र भास्त्रायण ग्रहणं यत्र भवति तत्र निवास विषये तस्य ग्रहणं भवति अत्र देवयातूनाम् अपत्यानि दैवयात्वः इति गोत्र प्रत्यान्तम् एव एतस्य राजन्यदिगणे अत्र पाठः वर्तते एवं भास्त्रायण इत्यस्य तत्र अरिहण इति गण पठिते गण विषये पाठः वर्तते तस्मिन् विषये अत्र एतत् कथनं वर्तते अतः अत्र यद्यपि न्यायनपत्यादिषु घादि प्रत्ययानां तत्र अभावः सिद्ध्यति तथापि स्पष्ट प्रतिपत्तये भाष्यकारः अत्र
ज्ञापकानि उपस्थापयति तत्र विशेषण शब्द सन्निधाने सामान्य शब्दः उपादीयमानः तत्रैव वा विशेषे अवतिष्ठते यथा वृक्षस्सिंशपा अत्र वृक्षस्सिंशपा इत्युक्ते वृक्ष इति शब्दः शिंशपा वृक्षस्य बोधकः भवति अन्यस्य बोधकः न भवति यथा दधि ब्राह्मणेभ्यो दीयतां तक्रं कौण्डिन्याय इत्यत्रापि तक्रदानेन कौण्डिन्यस्य दधिदानस्य बाधः भवति एवं रूपेण तथा चिन्तितं वर्तते फलदात्रापि शेष इत्यस्य अधिकारस्य सत्त्वात् अपत्यादिषु अर्थेषु घादीनां प्रवृत्तिर्न भवति एवं रूपेण एतस्य अधिकारस्य अथ च तत्र विधिसूत्रस्य विषयेपि सम्यक्तया कैयटग्रन्थे उद्योतग्रन्थे च तत्र प्रतिपादितं वर्तते। यद्यपि एतस्य सूत्रस्य प्रत्याख्यान विषये चर्चा जायते यदा एतस्य सूत्रस्य प्रत्याख्यानं क्रियते तदा अत्र चाक्षुषं रूपं श्रावणः शब्दः चातुरं शक्तम् आश्वो रथः दार्शदः शक्तः एतेषां शब्दानां तत्र सिद्धिः कथं भवितुमर्हति तस्मिन् विषये कैयटः कथयति तस्येदम् इति संस्कृतं भक्षा इति अत्र इदं शब्देन जातशब्देन समेषां ग्रहणात् तदर्थेपि तत्र कार्यं भवितुमर्हति अतः अत्र शेष इति सूत्रस्य अभावेपि न कश्चन दोषः एवं रूपेण यत्र साधयितुं शक्यते तथापि अत्र शेष इत्यस्य अधिकारसूत्रत्वेन ग्रहणात् अथ च तत्र विधिसूत्रेणैव ग्रहणात् तत्र प्रयोगसिद्धि अपि तत्र ज्ञापकं विनैव सिद्ध्यति यतो हि अत्र भाष्यकारः एवं स्वीकृतवान् यत् न केवल उच्चारणकृत गौरवम् एवं गौरवं भवति न तत्र ज्ञानकृतं गौरवम् इति काचन राजाज्ञा वर्तते तात्पर्यम् इत्थं वर्तते यद् यथा तत्र उच्चारणकृत गौरवं भवति तथैव विचारकृतं गौरवमपि गौरवं भवति तत्र शेषे इत्यधिकारसूत्रस्य विधिसूत्रस्य वा स्वीकारापेक्षया एतस्य तत्र प्रत्याख्याने तावत् तथा लाघवं नास्ति तो विचारकृतं गौरवं तत्रापि स्यात् तदपेक्षया सूत्रपाठः एव वरं तस्मात् हेतुः सूत्रपाठः भगवता पाणिनिना अत्र स्वीकृतः वर्तते। अग्रे तावत् सूत्रं वर्तते राष्ट्रावारपारात् खखौ। एतस्य सूत्रस्य विषये अत्र काशिकाकारः कथयति राष्ट्रशब्दात् अवारपार शब्दात् यथा संख्यां घ ख इत्येतौ प्रत्ययौ भवतः यतो यत्र प्रकृतिद्वयी वर्तते तत्र राष्ट्र इति अवारपार इति एताभ्यां प्रकृतिभ्यां यथा संख्याम् अत्र घ खौ इत्येतौ प्रत्ययौ भवतः तेन यथा संख्यम् अनुदेशः समानाम् इति रीत्या राष्ट्र शब्दात् घ प्रत्ययः अवारपार शब्दात् तत्र ख प्रत्ययः तेन राष्ट्रियः अवारपारिणः इति प्रयोगद्वयं सिद्ध्यति। अवारपार इत्यत्र विपरीतः अपि कर्तुं शक्यते अतः अत्र पारावारिणः इत्यपि रूपं भवितुमर्हति। एवं पृथक् पृथक्तयापि अवारपार शब्दस्य ग्रहणं भवितुमर्हति। अवारिणः अवारे भवः या तत्र अवारिणः पारे भवः पारिणः इत्यपि तत्र शब्दसाधुत्वं भवति। प्रकृतिविशेषोपादानमात्रेण तावत् प्रत्ययः विधीयन्ते। प्रकृतिविशेषोपादानमात्रेण याः प्रकृतयः सन्ति ताभ्यः प्रकृतिभ्यः अत्र ते प्रत्ययः भविष्यन्ति तेषां तु जातादेव अर्थः समर्थविवक्ष पुरस्तात् वक्ष्यन्ते पुरस्तात् अग्रे यथा सप्तम्यन्तात् अयं प्रत्ययः भवति एवमेव तत्र पञ्चम्यन्तात् भवति षष्ठ्यन्तात् भवति। एतस्मिन् तत्र अर्थे अस्ति यथा जातार्थे भवति आगतार्थे भवति भवार्थे भवति तो अत्र अर्थनिर्देशः
समर्थ व्यक्ति निर्देशः अग्रे तेषां तथा कथं भवति इति आशयः। ग्राम शब्दात् य प्रत्ययः ख प्रत्यय इत्येतो प्रत्ययो भवतः ग्राम्यः ग्रामीणः। तो एवं रूपेण तत्सूत्रस्य व्याख्यानम् अत्र काशिकाकारेण विहितं वर्तते। भाष्यकारः यत्रापि बहु न वक्ति, केवलं एकमेव वार्तिकम् उपस्थाप्य एतस्य समाधानं विधाति। सः कथयति अवारपारात् विगृहीतादपि, अर्थात् अवारपारः इति शब्दः समस्तः शब्दः, अतः अत्र विगृहीता अर्थात् विग्रहावस्थायां भवतु। यथा अवारपार इति पदद्वयम्, अवार इति पार इति, तस्मात् विगृहीतात् केवलम् अवार शब्दात् पार शब्दात् तत्र ख प्रत्ययः भवति। तेन अवारिणः पारिणः इत्यपि रूपं सिद्ध्यति, अवारपारिणः इति भवति। अग्रे एकं पार इति विपरीताच्च, अर्थात् अवर पर इत्यत्र विपरीतावस्था भवति पारावार इति, तस्मादपि ख प्रत्ययः भवति। तेन पारावारिणः इति रूपं जायते। तो इत्थम् अत्र राष्ट्रावारपारात् घखौ इति सूत्रस्य व्याख्यानं भाष्यदृष्ट्या भवति। अग्रे तावत् सूत्रं वर्तते कर्त्र्यादिभ्यो ढके, अर्थात् तत्र कर्त्र्यादिगण पठितेभ्यः शब्देभ्यः अत्र ढकै प्रत्ययः भवति। यदा कत्रि इति शब्दः भवति, तो कत्रौ भवः कात्रेयकः, अत्र ढकै प्रत्ययः ढकै इत्यत्र ढ क इति अवशिष्यते, ढ इति स्थाने ए इत्यादेशः भवति। तेन कत्रि ढक इति भवति, ढक ढक इति स्थाने इ आदेशः इत्वात् आदिवृद्धि। तेन कात्रि एयक इति भवति। भवसंज्ञायां जातां यस्येति स्त्रीणीकारस्य लोपे वर्णसम्येन कात्रेयकः। एवं तत्र उम्भ शब्दात् औम्भेय औम्भेयकः एवं रूपेण श्रूयते। अत्र कत्रादिगणे कत्रि उम्भि पुष्कर पुष्कल मोदन कुंभी कुंडिन नगर बल्ली भक्ति महिष्मति चर्मणवती ग्राम उख्या कुड्या इत्यादि शब्दाः कत्र्यादिगणे पठिताः सन्ति। भाष्यकारः एतद्विषये केवलं सामान्येनैव कथयति, ग्रामाच्चेति वक्तव्यम्। कत्रादिगणे ग्राम शब्दस्यापि तत्र ग्राम शब्दस्यापि पाठाङ्गीकरणीया। तेन ग्रामे भवः ग्रामेयकः इति रूपं स्यात्। प्रश्नः भवति तर्हि तत्तर्हि वक्तव्यम्, अर्थात् ग्रामाच्च इति इत्यस्य ग्रहणमपि करणीयं वा उच्यते न वक्तव्यम्। तर्हि कथं ग्रामेकः इति शब्दः सिद्धः स्यात्? उच्यते कत्रादिभ्यो ढक इत्यत्र ग्रामात् इत्यानुवर्तिष्यते, ग्रामात् इत्यस्यापि तत्र अनुवृत्तिः क्रियते, अर्थात् कृत्रादिगणे तस्य पाठाङ्गीक्रियते। तेन कात्रेयकः यथा सिद्धते तथैव ग्रामेकः इत्यपि सिद्धः स्यात्। पृथक्तया ग्रामात् इति वाक्यकथनस्य आवश्यकता नास्ति इति तात्पर्यं वर्तते भाष्यकारस्य। अग्रे तावत् सूत्रं वर्तते कुलकुक्षि ग्रीवाभ्यः श्वास्य लङ्कारेषु इति सूत्रं वर्तते। एतस्य सूत्रस्य विषये अत्र काशिकाकारः कथयति यत् कुल कुक्षि ग्रीवा शब्देभ्यः अत्र यथासंख्यं श्वन् असि अलंकार इत्येतेषु जातादिषु अर्थेषु ढकय प्रत्ययः भवति। यथा कुले भवः श्व इति विग्रहे अत्र कुल शब्दात् ढकय प्रत्यय कृते श्व अर्थे अकौलेयकः श्व इत्यर्थः भवति। अन्ये अर्थे यथा कुले भवः कश्चन व्यक्तिविशेषः सः कौलः कथ्यते। एवं कुक्षि शब्दात् असि विषये, असि नाम तत्र खड्गः, तस्य यः वर्तते तस्य विषये कौक्षे भवः कौक्षेयकः असि। अत्र कुक्षि शब्दात् कुक्षौ भवः कौक्षेयकः असि अत्र असि अर्थे अत्र कुक्ष शब्दात् ढकय सति कौक्षेयकः भवति, अन्य अर्थे कौक्षः इति भवति।
एवमेव ग्रीवा शब्दात् ग्रीवा गैवेयकः ग्रीवायां भवः अलङ्कारः ग्रैवेयकः अत्रापि ग्रीवा शब्दात् ढके प्रत्यय कृते भवति ग्रैवः अत्र अन्यार्थे भवति। एवम् अत्र एतस्य व्याख्यानम् एतत् सूत्रस्य काशिका ग्रन्थे वर्तते। अत्र भाष्यकारः एतद्विषये कथयति अयं योगः शक्यः अवक्तुम्। एतस्य सूत्रस्य वस्तुतः आवश्यकता नास्ति। एतस्य सूत्रस्य तत्र उपदेशं विनैव तत्र कौलेयकः कौक्षेयकः ग्रैवेकः इत्यादि शब्दानां सिद्धिः भवितुम् अर्हति इति एतस्मात्। किन्तु प्रश्नः भवति कथं कौलेयकः स्यात्? तदा उच्यते कुलस्यापत्यम् इति विग्रहे कुक्षिग्रीवात् तु कन ढयः अर्थात कुक्षि शब्दात् ग्रीवा शब्दात् तत्र ढय प्रत्ययः भवति कन इति भवति। तेन कौक्षेयकः ग्रैविकः इति रूपसिद्धिः स्यात्। कुलस्य अपत्यं कौलेयकः कुक्षिग्रीवादपि एवं रूपेण ढयन्तात् तत्र कन भविष्यति। तेन कौक्षेयकः ग्रैवेकः इति शब्दानां सिद्धिः स्यात्। किमर्थम् अत्र भवितुम् अर्हति? यतो हि ढय प्रत्ययः पूर्वं कथितः वर्तते एवं स्वार्थिकः कन प्रत्ययोऽपि कथितः वर्तते। तेनैव एतस्य सर्वस्य सिद्धिः स्यात्। कौलेयकः कौक्षेयकः ग्रैवेयकः तत्र कथम् एतत् सूत्रं पठितं भगवता पाणिनिना? एतस्य सूत्रस्य वस्तुतः प्रत्याख्यानमेव वरम् इति धिया एतत् सूत्रं प्रत्याख्यातवान् भाष्यकारः। किन्तु वयम् एतस्मिन् विषये किञ्चित् पाणिनिदृष्ट्या विचारं कुर्मः। किम् एतस्य सूत्रस्य प्रत्याख्यानं भवति वा? यतो हि कार्यम् एवम् अस्ति यत् पूर्वम् अपत्यादि अर्थे तत्र कुलस्य प्रत्ययमेव रूपेण पूर्वं ढय प्रत्ययं करोतु तेन कौलेयः इति रूपं स्यात्। तेन कौलेयः एव कौलेयकः इति रूपेण स्वार्थिकः कन प्रत्ययः स्यात्। तो अनया रीत्या अत्र प्रक्रियायां तत्र गौरवं भवति। एतत् सूत्रकरणे किम् अर्थविशेषे एव तस्य शब्दस्य तत्र प्रयोगः स्वीक्रियते। अन्येषु अर्थेषु तथा प्रयोगः न भवति। तेन कौक्षेयकः इत्यनेन केवलं तत्र असि विषये एव तत्र प्रयोगः स्यात्। एवं ग्रैवेकः इति तत्र अलङ्कार विषये प्रयोगः स्यात्। अन्यथा तत्र पूर्वं ढय प्रत्यय विधानं तत्र अपत्या तत्र जात्याद्यर्थे अनन्तरं स्वार्थिक क प्रत्यय विधानम् अनन्तरम् अर्थविशेषे तेषां प्रतिज्ञापनं। तो अत्र ज्ञानकृतं प्रक्रियाकृतं गौरवं तत्र प्रत्याख्याने अधिकं भवति। केवलं सूत्रस्य उपदेशः न भवति किन्तु सर्वं कार्यं तत्र अधिकं भवति। तदपेक्षया अनेनैव सूत्रेण सर्वं तत् क्रियते। तत्र अर्थविशेषस्यापि निर्देशः सम्पद्यते प्रत्ययस्यापि निर्देशः सम्पद्यते। एकेनैव सूत्रेण समेषां कार्याणां तत्र समवधानात् तत्र भिन्न भिन्न कार्यस्य कल्पना भिन्न भिन्न रूपेण तथा विधानं तत्र प्रक्रियाकृतं तत्र ज्ञानकृतं गौरवस्य आधिक्यात् उच्चारणकृत गौरवम् एव आश्रयणीयम् इति धिया एतत् वर्तते। अत्र एतस्य सूत्रस्य प्रत्याख्यानं वस्तुतः अत्र एकदेशी स्वरूपमेव इत्येव वक्तुं शक्यते इति तात्पर्यस्य विषयः। अस्मात् हेतुः एतस्य सूत्रस्य तथा प्रत्याख्यानं न भवति एवम् अत्र विचारणीयमस्ति। अग्रे तावत् सूत्रं भवति कापिष्याः स्फक् इति सूत्रमस्ति। कापिष्याः स्फक् इति सूत्रविषये तत्र तावत् काशिकाकारः किं कथयति? काशिकाकारः कथयति कापिशी शब्दात् स्फक् प्रत्ययः भवति शेषे अर्थे।
अत्र ष्फक् इत्यत्र षकारः किमर्थः कृतः तदा उच्यते षकारः ङीषोऽर्थः षिद्गौरादिभ्यश्च इति सूत्रेण ङीषविधानार्थम् अत्र कृतं भवति। तेन अत्र कापिष्यां भवः इत्यादिषु अर्थेषु अत्र ष्फक् प्रत्यये कृते सति फो इत्यस्य आयन् इति आदेशे कापिशायन मधु कापिशायनी द्राक्षा इत्येवं रूपेण एते प्रयोगाः सिद्ध्यन्ति। अग्रे तावत् एकं वार्तिकमपि वर्तते अत्र यत् वाल्योर्दिपर्दिभ्यश्चेति वक्तव्यम् अर्थात वाल्हि शब्द ऊर्दि शब्द एवं पर्दि शब्द वाल्योर्दि पर्दिभ्यश्चेति वक्तव्यम्। तो वाल्हि शब्दात् ऊर्दि शब्दात् पर्दि शब्दात् अत्र ष्फक् प्रत्ययः भवति। तेन बाल्हौ भवा बाल्वायिनी तत्र ऊर्दौ भवः और्दायिनी पर्दौ भवः पारदायिनी एवं रूपेण एते शब्दाः सिद्धाः भवन्ति। एवं रूपेण काशिकग्रन्थे एतस्य सूत्रस्य व्याख्यानं वर्तते। भाष्यकारः अपि केवलं वाल्ह्योर्दिपर्दिभ्यश्चेति वक्तम् इत्येव तत्र वार्तिकम् अत्र उपन्यस्तवान्। तेन बाल्हायिनी और्दायिनी पारदायिनी इति अत्र एते प्रयोगाः भवन्ति। एवं रूपेण एतेषां सूत्राणां समेषां व्याख्यानम् अत्र सम्पद्यते। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।